శ్రీ శ్రీగురుభ్యో నమ శ్రీమద్విఖనస మహాగురవే నమ శ్రీ శ్రీనివాస సూరిగారిచే విరచితమైన శ్రీ విఖనస సప్తరత్న మాలిక ఎందు వారి వైశిష్ట్యాన్ని వర్ణనను ఎంతో అర్ధవంతముగా పొందుపరిచినారు అట్టి విఖనస సప్తరత్న మాలికని విని తరిద్దాం सुरासुरोत्तमोत्तमाङ्गलग्नविज्वलन्महत्किरीटकोटिपद्मरागधृष्टिरञ्जिताङ्ग्रिभूः मरीचिकास्य पात्रिभृग्वगस्य योगिपुङ्गवै समावृतो मुनीश्वरः सदा तनोतु मङ्गलं नमामि नागराजवैरिवाहनात्मसम्भवम् चकोरबन्धुकोकबन्धुलोचनं मुनीश्वरं रधाङ्गपाञ्चजन्यपुण्ढरीकदारिणं विभुं ललाटपट्टिका विराजितोर्ध्वपुण्ड्रकं सधा सुवर्णकुण्डलोज्ज्वलत्कपोलमण्डलं मुनिं सितोपवीतभूषितं सरोजपत्रलोचनम् भवान्तकं मुरान्तकाङ्घ्रिपद्मशक्तमानसं सरोजमालया विराजमानवक्षसं भजे कृपाकटाक्षदोरणीनिरुद्धदुद्धापदं नमामि योगिपुङ्गवं कुरङ्गवर्यवाहनम् ప్రఫుల్లపుండరీక శారదాంబుదాబ్జశంకరామృతంశురాజ తాద్రికాశుష్పశుక్ల విగ్రహం తమాల తాల చూత పూగ నారికేళకేసరాతి ముక్తమంజుల మేధ చంపకాది పాదపై वराहपञ्चतुण्डधार्तराष्ट्रभल्लुकाधिभिर्मृगैर्विराजतेन नैमिसाख्यका नेष्टितं पटीरचर्चितोरसम्मृडीषु तेन सेवितं कठीतटे ते धगद् धगत्तुटिन्निभांसु सम्भजे घटीसुतेन वन्दितम् वन्दितं जटिट्कदम्भनायकम् कठीरवासिभिर्वृतं सरस्थटीनिवासिनं मुरारिनाभिपङ्कजोद्भवाग्रजं मुनीश्वरं नमामिकम्बुकन्दरं प्रवालकोमलाधरं सुरामयूकककुन्दमन्दहासशोभिताननं जितप्रसूनबानदेहकान्तिमण्डलं सदा ಇಂದಿರೇತನೆ ವಾಸಿ ಸುದೆ ಕೃಷ್ಣಭಟ್ನಂದನೇನ ಸಪ್ತರತ್ನಮಿಕ ಶ್ರೀನಿವಾಸ ಸೂರಿನಾ ಗುರೋರನುಗ್ರಹಕೃತ ಭಾರ್ಗವೀಯ ಭಗದೇಯ ಮೌನಿವರ್ಯ ಸದ್ಗುರೋ ಭಗವೀಯ ಭಾಗದೇಯ मऊनिवार्य सद्गुरोः